श्री शिवरक्षा स्तोत्रम। आज हम आप सभी भक्तों के लिए श्री शिवरक्षा स्तोत्र श्रवण कराने जा रहे हैं, जो स्तोत्र भगवान शिव की शरण में आने वाले सभी भक्तों को अनेक प्रकार से लाभ प्रदान करता है। यह स्तोत्र न केवल भौतिक सुख समृद्धि प्रदान करता है, बल्कि आध्यात्मिक उन्नति का मार्ग भी प्रशस्त करता है। यह स्तोत्र भक्तों को सभी प्रकार के संकटों, दुखों और नकारात्मक शक्तियों से बचाता है। भगवान शिव अपने भक्तों को हमेशा सुरक्षित रखते हैं। शिव रक्षा स्तोत्र का नियमित पाठ करने से मन शांत होता है और तनाव कम होता है। यह स्तोत्र भक्तों को आंतरिक शांति और सुख प्रदान करता है। इसके अलावा यह स्तोत्र प्राणी की संपूर्ण मनोकामनाओं को पूर्ण करता है, आध्यात्मिक विकास करता है और सकारात्मक ऊर्जा का संचार करता है। आत्मविश्वास को बढ़ाने वाला यह स्तोत्र नित्य आप सभी भक्त श्रद्धा और भाव भक्ति के साथ में अवश्य श्रवण करें। आइए श्रवण करते हैं। श्री शिवरक्षा स्तोत्रम विनियोगः। श्री गणेशाय नमः। अस्य श्री शिवरक्षा स्तोत्र मंत्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः। श्री सदाशिव प्रीत्यर्थं शिवरक्षा स्तोत्र जपे विनियोगः। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः। भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः। नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागत वत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः। भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत्। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः।
श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभार संहर्ता
करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धु सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः
शक्तिनी पातु दीनार्त शरणागत वत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागत वत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागत वत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः
जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरांसितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः
एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं। गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः। नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः। भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः। चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये
त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदा शिवः एतां शिवबलोपेतां रक्षां यः सुकृति पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्त्रैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः
भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक्। हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणासिन्धु सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो
याज्ञवल्क्य तथा लिखत। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा। घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः। श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक्। हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः। जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात्। अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम्
अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकंधरः श्रीकंठः पातु मे कंठं स्कंधौ विश्वधुरंधरः भुजौ भूभार संहर्ता करौ पातु पिनाकदृक् हृदयं शंकरः पातु जठरं गिरिजापतिः नाभिं मृत्युंजयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्त्य कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्य तथा लिखत् श्रीशां सदाशिवार्पणमस्तु। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरी विनायकोपेतं पंचवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं
शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु भालम् अर्धेन्दुशेखरः नयने मदनध्वंसी कर्णो सर्पविभूषणा घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कंधरां सितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वरः पातु जानुनी जगदीश्वरः जंघे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिंधु सर्वांगानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् सा भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्यस्तैलोक्ये विचरन्ति ये दूरादासु पलायन्ते शिवनामाभिरक्षणात् अभयं करन्नामेदं कवचं पार्वतीपतेः भक्त्या विभर्ति कंठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत्। श्रीशां सदाशिवार्पणमस्तु।